ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ತುಂಬ ವರ್ಷದ ನಂತರ ಇಂತಹ ಚಂದ್ರದರ್ಶನ ಬಂದಿದೆ. ನಾನು ಹೀಗೆ ಯಾಕೆ ಹೇಳ್ತಿದ್ದೇನೆಂದ್ರೆ, ಇದು ಈ ವರ್ಷದ ಮೊದಲ ಚಂದ್ರ ದರ್ಶನ ಮತ್ತು ಇವತ್ತು ತುಂಬ ಅಪರೂಪಕ್ಕೆ ಬರುವ ಬ್ರಹ್ಮಯೋಗವು ಚಂದ್ರದರ್ಶನದ ದಿನ ಬಂದಿದೆ. ಚಂದ್ರದರ್ಶನದ ಈ ದಿನದಂದು ಚಂದ್ರದೇವ್ರನ್ನು ನೋಡಿ ಅವರಿಗೆ ನಮಸ್ಕರಿಸಿದರೆ ಮನಸ್ಸಿನ ದುಃಖಗಳು ದೂರವಾಗ್ತವೆ, ಭಯ ದೂರವಾಗ್ತದೆ ಮತ್ತು ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಮನಸ್ಸಿಗೆ ಬರುವುದಿಲ್ಲ. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವ ಚಂದ್ರ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ 108 108 ಬಾರಿ ಚಂದ್ರದೇವ್ರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಕೇಳಿದ್ರೆ ಬೇಡಿದ ವರದಾನಗಳೆಲ್ಲ ತುಂಬಾ ಬೇಗ ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ಉತ್ತಮ ಆರೋಗ್ಯ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ, ದೀರ್ಘಾಯುಷ್ಯ ಲಭಿಸುತ್ತದೆ, ಜೀವನ ಅಮೃತದ ರೀತಿಯಾಗ್ತದೆ, ಬದುಕಿನ ಅಂಧಕಾರ ಕಳೆಯುತ್ತದೆ, ಮನಸ್ಸಿನ ಕಲ್ಮಶಗಳು ದೂರವಾಗಿ ಮನಸ್ಸು ಶುದ್ಧವಾಗ್ತದೆ ಮತ್ತು ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಅಪಾರ ಆಶೀರ್ವಾದ ಲಭಿಸ್ತದೆ. ಇವತ್ತು ಶ್ರೀ ಚಂದ್ರದೇವರಿಗೆ ಗಂಧ ಮತ್ತು ಅರಶಿನ ಮಿಶ್ರಿತ ಜಲವನ್ನು ಅರ್ಪಿಸಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ, ದೇವರ ಕೋಣೆಗೆ ಬಂದು ಶ್ರೀ ಶಿವದೇವರಿಗೆ ಮತ್ತು ಶ್ರೀ ಚಂದ್ರದೇವರಿಗೆ ಬಿಳಿ ಬಣ್ಣದ ಹೂವನ್ನು ಇಡಿ ಮತ್ತು ನೈವೇದ್ಯಕ್ಕೆ ಹಾಲು ಅಥವಾ ಹಾಲಿನಿಂದ ತಯಾರಿಸಿದ ಸಿಹಿ ತಿಂಡಿಯನ್ನು ಅರ್ಪಿಸಿ. ಈ ರೀತಿ ಮಾಡುವುದ್ರಿಂದ ಜಾತಕದಲ್ಲಿರುವ ಚಂದ್ರದೇವರಿಗೆ ಸಂಬಂಧಿಸಿದ ದೋಷಗಳು ದೂರವಾಗ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವತ್ತಿನಿಂದ ಯಾವ ಮಾಸ ಶುರುವಾಗುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ಚೈತ್ರ ಮಾಸ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಘು ಕೆ ಭಟ್. ರಘು ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಚಂದ್ರದೇವರ ಲೋಕದಲ್ಲಿ ಇದರಲ್ಲಿ ಏನಿದೆ? ಎ ಅಮೃತ, ಬಿ ವಿಷ, ಸಿ ನಂಜು, ಡಿ ಪಾಷಾಣ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರದರ್ಶನ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಚಂದ್ರದೇವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं। विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं। विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहम्। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम् वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्। वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विधुं तं प्रणमाम्यहं। सोमं देहि ममारोग्यं सुधापूरितमण्डलम्।